यादवाद्री इति कथ्यते। अस्य तृणारायणपुरम् इति अन्यत् नाम अस्ति। आचार्यः रामानुजः अत्र आगत्य एतत् क्षेत्रं जीर्णोद्धारं कृतं तैः, अतः तृणारायणस्य वल्मीकात् उद्धृतं तैः पुनर्प्रतिष्ठापितम्। अतः अस्य तृणारायणस्य आवासस्थानं तृणारायणपुरम् इति उच्यते। इदानीं तु नूतनतया मेलुकोटे इति कथ्यते। अत्र ज्ञानमण्डपः इति अपि अस्य अन्यत् नाम। प्रधानतया श्रीवैष्णवसम्प्रदाये रामानुजसम्प्रदाये चतुर्धामाः सन्ति। प्रथमं तावत् तत्र श्रीरङ्गम् इति प्रसिद्धम्, अन्यत् तिरुपतिवेङ्कटेश्वरस्य, अन्यत् तथा कञ्ची, इदं तृणारायणपुरम् अथवा यादवाद्रि यदुशैलम् इति अस्य नामानि। अत्र रामानुजः द्वादशवर्षपर्यन्तम् अत्रैव स्थित्वा अस्य मूर्तेः आराधनं कृत्वा जीर्णोद्धारमपि सम्यक् कृतवान्। प्रायः अत्र द्विशततमे तत्र गदक् इति अस्ति, ज्ञायते वा? तत्र वीरनारायणः गदक् मध्ये अस्ति। तदपि रामानुजकाले एव तस्य आदेशात् तत्र स्थापनं कृतं तन्मन्दिरं। पञ्चनारायणक्षेत्रं प्रसिद्धं कर्णाटके, एतत्तु अत्र तोण्डरूर् मध्ये नम्बिनारायणः इति, तथा कीर्तिनारायणः इति तलकाडु मध्ये, अन्यत् तत्र बेलूर् मध्ये सौम्यनारायणः, गदग् मध्ये वीरनारायणः, तथा गुण्डलपेटे इति तत्र कोळ्ळेगाल मैसूर् मध्ये तमिळ्नाडु गमनसमये तत्र आगच्छति गुण्डलपेटे, तत्र विनयनारायणः इति एकम् अस्ति। एतत् जीर्णोद्धारक्षेत्रं तत् पञ्चमपि तैरेव प्रतिष्ठापितं, नूतनतया स्थापितं तत् पञ्चनारायणक्षेत्रम्। अत्र अत्यन्त अभिमानक्षेत्रं रामानुजस्य एतत् यादवाद्रिः। तस्य अन्तिम आदेशः अन्तिम आशयः एवमासीत्, षडाशयाः आसन्, तन्मध्ये एकं कुटीं कृत्वा तस्मिन् यदुगिरितटे नित्यवसतिः। अत्र यादवाद्रौ यदुगिरौ कुटीं केवलं कुटीं वा कृत्वा एकदिनपर्यन्तं वा द्विदिनपर्यन्तं वा अत्र स्थातुम् अवश्यं स्थातव्यम् इति तैः आदिशन् शिष्याणां प्रति। अत्र मूर्तिः दर्शनमभूत् इति मन्ये। रामानुजस्य मूर्तिरस्ति तत् मन्दिरे, तत्र उत्सवमूर्तिः। तैरेव तस्मिन् काले यदा शिष्याः तदा रामानुजः पुनः श्रीरङ्गं प्रति गन्तुम् उत्सुकाः आसन्, तत्समये शिष्याः तत्र अतीव बलवन्तं कृत्वा तत्र अत्रैव स्थातुं तत्र प्रकर्षेण तत्र फोर्स् कृतम्। अतः तैरेव तत्र विग्रहं कारयित्वा तन्मध्ये तस्य प्राणान् प्रतिष्ठाप्य अरुळुपाड् इति तमिळ्भाषायां वदति, भो रामाय सम्बोधनं, भो रामानुजा इति अवदन्। तदा तस्मिन् विग्रहमध्ये अहं रामानुजः दासम् इति विग्रहमध्यात् तत्र वाक्यम् उद्धृतं, स्वप्राणान् तत्र प्रतिष्ठाप्य। अतः तस्य विग्रहस्य अतीव विशेषः, सहस्रवर्षाभ्यधिकम् अत्र आराधनं प्रतिदिनं तैः आराध्यन्ते। तत्र ये शिष्याः सन्ति प्रतिदिनम् आराधनं कुर्वन्ति। प्रथमतः रामानुजस्य आराधनानन्तरमेव तत्र मूलमूर्तेः आराधनं, यदा आचार्यः स्वानुष्ठानं कृत्वैव तत्र गन्तुं शक्यते। अनुष्ठानं विना यथा वयं न कुर्मः, तद्वत् आचार्यमुखादेव तत्र गमनम्, आचार्यद्वारा एव तत्र तिरुनारायणस्य विश्वरूपादिकं तत्र भवति। एतत्तु रामानुजस्य सम्प्रदायः। अनन्तरं तत्र बिट्टिदेवराजस्य विष्णुवर्धनः इति तस्य नामाङ्कितं तत्र परिवर्तनं कृत्वा वैष्णवदीक्षा दत्त्वा अनन्तरं मन्दिराणि जीर्णोद्धाराणि कृतानि। द्वादशवर्षानन्तरं ततः तत्र श्रीरङ्गं प्रति गतवान्। आचार्यस्य विग्रह त्रीणि विग्रहाणि अत्यन्तं विशेषः। एतत्तु एकम् अत्र ताम् उहन्द तिरुमेनि इति तमिळ्भाषायां तां स्वयमेव तस्य सान्निध्यं कृत्वा तत् स्थापितं, तस्य सान्निध्यम् अत्र अस्ति।